प्रलम्बितजटाबद्धम् चन्द्ररेखावतंसकम् नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितम् गोक्षीरधवलाकारम् चन्द्रबिम्बसमाननम् सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितम् गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितम् सर्वाभरणसंयुतं सर्वलक्षणसंयुतम् वीरासने समासीनं वेदयज्ञोपवीतिनम् भस्मधाराभिरामं तं नागाभरणभूषितम् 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 व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभम् सर्वेषां प्राणिनामात्मज्ञानापस्मारपृष्ठतः विन्यस्तचरणं सम्यग् ज्ञानमुद्राधरं हरम् सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकम् दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहम् धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलासनम् स्वात्मविद्याप्रदानेन सदा संसारमोचकम् रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतम् उपासकानां सर्वेषामभीष्टसकलप्रदम् दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणम् समागत्य महाभक्त्या दण्डवत् पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलम् प्रणम्य बहुशो देवं समाराध्य यथा बलम् समाराध्य यथा बलम् समाराध्य यथा बलम् रुद्रयत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः।